एतावानस्य महिमा अतोऽध्यायगुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयपुरुषः पादोऽस्येह बभात्पुनः ततो विश्वं विग्रहमतो शासनानशने अपि तस्मात् विराडजायत विराज अधिपूरुष सजात अत्यरिष्यत पश्चात् भूमि मतो परः यत्पुरुषेण अभिषा देवा यज्ञमदन्वत वसन्तोऽस्य वेदाख्यम् ग्रीष्म यत्म शरद्रवे सप्ताच तन्वहृदय त्रिसप्तसमिदकृता देवायज्ञं तन्वाणा अबद्धं पुरुषं वशं तयज्ञं वरेशे प्रोक्षन् पुरुषं जातमकृता तेन देवा यजन्ता साध्या ऋषयश्चे तस्माद् ज्ञातर्वरुदः